पुष्पं वेद पुष्पवामजावामशमान् भवते चन्द्रमाः अवापुष्पं पुष्पवामजावामशमान् भवते यय्यगुं वेद यो वामायितरं वेद आयनवान् भवते अग्निवारभामायितरम् आयनवान् भवते यो अग्नेरायितरं वेद आयनवान् भवते आभवग्नेरायितनम् आयनवान् भवति यय्यगुं वेद यो वामायितरं वेद आयनवान् भवति नक्षत्राणममायितरम् आयनवान् भवति नक्षत्राणमायितरं वेद आयनवान् भवति आभवे नक्षत्राणमायितरम् आयनवान् भवति यय्यगुं वेद यो वामायितरं वेद आयनवान् भवति ओम अग्निमेले प्रोगीतं यज्ञितदेवं ऋत्विजं गोदारं रत्नदातामं षट्पोदेश्वागा वायुस्तवायुश्चदेवसवितपार्वन्द देशकधामाय कर्मणि अग्नायातविदके तनो नाभ्यदादये निवोदशक्तिभर्गश्री संयोदेति रविष्टये आपवन्द विदये संयो रविष्णुनबन्धुनगा